रक्षस्थल नित्यवास रसिकां तत्क्षान्ति संवर्धिनी पद्मालंकृत पाणि पल्लव युगां पद्मासनस्थां श्रियं वात्सल्यादि गुणोज्वलां भगवती वंदे जगन्मातरं मंदवासरायुक्तायां राजा राष्ट्र अभिवर्धन गोत्रस्य नामदेस्य पत्नी समेतस्य पुत्रस्य सपुत्रकस्य सबांधकस्य क्षेम स्थैर्य धैर्य वीर्य आरोग्य ऐश्वर्य अभिवर्धम सकल कार्य अनुकूल सिद्धम श्री पद्मावती समेत श्री श्रीनिवास स्वामिनः कल्याणोत्सव आचार्य अध्यकरिष्ये गोविंद लक्ष्मी रमण गोविंद
पवित्रवत् पवित्रेण पुनाहिमा शुक्रेण देवदीद्यते अग्ने कृत्वा कृतो गुम्रणो यत्पवित्रमर्चिषे वाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्मपुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै वह्निस्तनवो वीतपृष्ठाः तया मदन्तस्वधमाद्येषु वयज्ञस्यामपदयोरयीणां वैश्वानरो रश्मिभिर्मा पुनातो पादः प्राणेने शिरोमयो भोः द्यावा पृथिवीपये सापयोभिः ऋतावरी यज्ञिये मा पुनीतां बृहद्भिः सविदस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा ये देवा अपुनतां येनापो दिव्यङ्गसः तेन दिव्येन ब्रह्मणा सर्भागं सबोधमश्नाति सुदितं मातरिश्वना पावमानीर्य अध्येति ऋषिभिः संभृतकं रसं तस्मै सरस्वतुहे क्षीरकं सर्पेर्मधोदकं पावमानी स्वस्य जनेः सुदुघा हि वयस्वतीः ऋषिभिः संभृतो रसः ब्राह्मणे स्वमृतकं हितं पावमानीर्दिशन्तु नः इमं लोकमथो अमं कामान् समर्थयन्तु नः देवीर्देवैः समाहृताः पावमानी स्त्ययनीः सुदुघा हि घृतश्च्युतः ऋषिभिः संभृतो रसः ब्राह्मणे स्वमृतकं हितं येन देवा पवित्रेण सहस्रधारेण पावमान्यः पुनन्तु मां राजापत्यं पवित्रं सतोजामकं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्मपुनीमहे इन्द्रसुनीति सहमा पुनातु सोमस्वस्त्या वरुणः समीच्या यमो राजा प्रमृणाभिः पुनातु मा जातवेदा मोर्जया पुनातु भोर्भुवस्वः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वंजिगं शन्नास्तद्विपदे सञ्चतुपदे ओम शांति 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 ही। तन्मे जिन्वदं क्षत्रकं सन्धत्तं तन्मे जिन्वदं निषकं सन्धत्तं तां मे जिन्वदं ओर्जकं सन्धत्तं तां मे जिन्वदं त्रैकं सन्धत्तं तां मे जिन्वदं पुष्टिकं सन्धत्तं तां मे जिन्वदं प्रजाकं सन्धत्तं तां मे जिन्वदं पशून् सन्धत्तं तां मे जिन्वदं सुतोषि जनधाः देवास्त्वा शुक्रपा प्रणयन्तु वीरा प्रजा प्रजनयन्तरिः शुक्रशुक्रशोचिषा तोषि जनधाः देवास्त्वामन्थिपा प्रणयन्तु सुप्रजा प्रजा प्रजनयन्तरिः मन्थि मन्थि शोचिषा सञ्जग्मानो दिवा पृथिव्यायुः सन्धत्तं तन्मे जिन्वदं प्राणकं सन्धत्तं तन्मे जिन्वदं वानकं सन्धत्तं तन्मे जिन्वदं दानकं सन्धत्तं तन्मे जिन्वदं चक्षुस्सन्धत्तं तन्मे जिन्वदं श्रोत्रकं सन्धत्तं तन्मे जिन्वदं मनःसन्धत्तं तन्मे जिन्वदं वाचकं सन्धत्तं तन्मे जिन्वदं आयुस आयुर्मे धत्तम् आयुर्यज्ञाय धत्तम् आयुर्यज्ञपदये धत्तम् प्राणस्थ प्राणं मे धत्तम् प्राणैयज्ञाय धत्तम्
प्राणयज्ञवतये धत्तं चक्षुस्थश्चक्षुर्मे धत्तं चक्षुर्यज्ञाय धत्तं चक्षुर्यज्ञवतये धत्तं श्रोत्रज्ञस्थश्रोत्रं मे धत्तं श्रोत्रयज्ञाय धत्तं श्रोत्रयज्ञवतये धत्तं तौ देवो शुक्रामंसिनौ कल्पयतं दैवीर्विषः कल्पयतं मानुषीः विषमोर्जमस्मासु धत्तं प्राणान् पशुश प्रजां मयि च यजमाने च निरस्तश्चण्डः निरस्तो मर्कः अपनुत्तौ षण्डामर्कौ सहामुना शुक्रस्य समिदसि मंसिनः समिदसि सप्रथमः सङ्कृतिर्विश्वकर्मा सप्रथमो मित्रो वरुणो अग्निः सप्रथमो बृहस्पतिश्चिकित्वान् तस्मा इन्द्राय सुतमाजुहोमि कृत्तिका स्वग्निमादधीता एतत्त्वा अग्नेर्नक्षत्रं यत्कृत्तिकाः स्वायामेवैनं देवतायामाधाय भवत्यसि भवति मुखं वा एतन्नक्षत्राणां यत्कृत्तिकाः यः कृत्तिका स्वग्निमाधत्ते मुख्य एव भवति अथो खलु अग्निनक्षत्रमित्यपचायन्ति गृहान् हदाहुको भवति प्रजापती रोहिण्यामग्निमसृजता देवारोहिण्यामादधत ततो वैते सर्वान् रोहानरोहन् तद्रोहिण्यैरोहिणी त्वं यो रोहिण्यामग्निमाधत्ते रुध्नात्येव सर्वान् रोहान् रोहति देवा वै भद्रा सन्तोऽग्निमाधित्सन्ता तेषामनाहितोऽग्निरासीत् अथैभ्यो वामं वस्वपाक्रामत् ते पुनर्वस्वो रादधत ततो वैतान् वामं वसोपावर्तत यः पुरा भद्रस्सन् पापीयान् स्यात् स पुनर्वस्वोरग्निमादधीता पुनरेवैनं वामं वसोपावर्तते भद्रो भवति यः कामये ददानकामा मे प्रजास्युरिति स पूर्वयो फल्गुण्योरग्निमादधीता हर्यं नो वा एतन्नक्षत्रं यत्पूर्वे फल्गुणि हर्यमेति तमाहुर्यो ददाति तानकामा अस्मै प्रजा भवन्ति यः कामयेत भगी स्यामिति स उत्तरयो फल्गुण्योरग्निमादधीता भगस्य वा एतन्नक्षत्रं यदुत्तरे फल्गुणि भग्येव भवति कालगञ्जा वै नामासुरा आसन् तेषु वर्गाय लोकायाग्निमचिन्वद पुरुषैष्टकामुपादधात् पुरुषैष्टकां स इन्द्रो ब्राह्मणो ब्रुवाण इष्टकामुपाधत्तां एषा मे चित्रानामेति तेषु वर्गं लोकमाप्रारोहन् स इन्द्र इष्टकामावृहत् ये वागीर्यन्तां ये वागीर्यन्तां तपूर्णावभयो भवन् द्वा उदपततां तौ दिव्यौ स्वानावभवतां यो भ्रातृव्यभान् स्यात् स चित्रायामग्निमादधीताम् अवकीर्यैव भ्रातृव्यान् ओजो बलमिन्द्रियं वीर्यमात्मन्धत्ते वसन्ता ब्राह्मणो अग्निमादधीता वसन्तो वै ब्राह्मणश्चतुः स्वेवेन मृता बाधाय ब्रह्मवर्चसि भवति मुखं वा एतदतूनां यद्वसन्तः यो वसन्ताग्निमाधत्ते मुख्य एव भवति अथो यो निमन्तमेवैनं प्रजातमाधत्ते ग्रीष्मे राजन्य आदधीता ग्रीष्मो वै राजन्यस्यर्तुः स एवैन मृता बाधाय इन्द्रिया वै भवति शरदि वैश्य आदधीता शरद्वै वैश्यस्यर्तुः स एवैन मृता बाधाय असवान् भवति अपूर्वयो फल्गुण्योरग्निमादधीता एषा वै जघन्या रात्रिसंवत्सरस्य यत्पूर्वे फल्गुणी वृष्टित एव संवत्सरस्याग्निमाधाय पापीयान् भवति उत्तरयो रादधीता एषा वै प्रथमा रात्रिसंवत्सरस्य यदुत्तरे फल्गुणी मुखत एव संवत्सरस्याग्निमाधाय वसीयान् भवति अथो खलु यदैवैनं यज्ञम् उपनमेत् अथा दधीता सैवास्यर्थिः उद्धन्ति यदेवास्यामेध्यं तदपहन्ति अपोवोक्षति शान्ति सिगतानिवपति
एतद्वाग्नेर्वैश्वानरस्य रूपम् रूपेणैव वैश्वानरमवरुन्धे कोशान्निवपति पुष्टिर्वा एषा प्रजननम् यदोषा आह पुष्ट्यामेव प्रजननेऽग्निमाधत्ते अथो संज्ञान एव संज्ञानगृह्येतत्त्वसूना यदोषा आह या वा पृथिवी सहास्ता देवी यति अब्रूता अस्मे वनौ सह यज्ञयमिति यदमुष्या यज्ञयमासीत् तदस्यामदधात् अवोषा भवन् यदस्या यज्ञयमासीत् तदमुष्यामदधात् तदश्चन्द्रमसि कृष्णम् पूषान्निवपन्नदोऽध्यायेत् या वा पृथिव्योरेव यज्ञयज्ञिमाधत्ते अग्निदेवेभ्यो निदायत आघोरूपं कृत्वा सपृथिवीं राविशत् स भूते कृत्वा न पृथिवीमनुसमचरत् यदाघुकरीशमभवत् यदाघुकरीशवंशंहारो भवति यदेवास्य तत्रन्यक्तं तदेवावरुन्धे पोर्जं वा एतकं रथं पृथिव्या उपदीका उद्विहन्ति यद्वल्मीकं यद्वल्मीकवपासं भारो भवति ऊर्जमेव रसं पृथिव्या अवरुन्धे अथो श्रोत्रमेव श्रोत्रगृह्येतत् पृथिव्याः यद्वल्मीकः अवधिरो भवति एवं वेद प्रजापति प्रजासृजत तासामन्नमुपाक्षीयत ताभ्यस्सोदमुपप्राभिणत् ततो वैतासामन्नन्नाक्षीयत यस्य सुदसंहारो भवति नास्य गृहेऽन्नं क्षीयते आपोपा इदमग्रे सलिलमासीत् येन प्रजापतिरश्राम्यत् कथमिदग् स्यादिति सोपश्यत्पुष्करपर्णं तिष्ठत् सोमन्यत अस्ति वै तत् यस्मिन्निदमधितिष्ठतीति सवराहो रूपं कृत्वा पण्यमज्जत् सपृथिवीमधार्षत् तस्यावहत्योदमज्जत् तत्पुष्करपर्णे प्रथयत् यदप्रथयत् तत्पृथिव्यै पृथिवित्वम् अभूत्वा इदमिति तद्भौम्यै भौमित्वं तान् दिशो नुवादसमभवत् कागुं शर्कराभिरदृगृह्मत् सिंहयिनो भूदिति तच्छर्कराणागुं शर्करत्वं यद्वराहमिहतकं संहारो भवति अस्यामेव सम्वत्कारमग्निमाधत्ते शर्करा भवन्ति धृत्यये अथो सन्त्वायां सरेदाग्निराधेय इत्याहुः आपो वरुणस्य पत्नय आसन् ताग्निरभ्यध्यायत् ताः समभवत् तत्सरेदपरावदत् तद्धिरण्यमभवत् यद्धिरण्यमुपास्यति सरेतसमेवाग्निमाधत्ते पुरुषयिन्वै स्वाद्रेतसो बीभत्सत इत्याहुः परतौ वा आस्यत्यबीभत्सायै अतिप्रयच्छति आर्तिमेवातिप्रयच्छति अग्निर्देवेभ्यो निदायत अश्वरूपं कृत्वा सोऽस्वच्छे संवत्सरमतिष्ठत् तदस्वच्छस्याश्वत्सत्वं यदा स्वच्छसंहारो भवति यदेवास्य तत्रन्यक्तं तदेवावरुन्धे देवावावोर्जम्य भजन्त तत उदुम्बर उदतिष्ठत् ऊर्ध्वा उदुम्बरः यदौदुम्बरसंहारो भवति ऊर्जमेवावरुन्धे तीयस्यामितो दिविसोम आसीत् अङ्गायत्र्याहरत् तस्य वर्णमच्छिद्यत तद्वर्णोऽभवत् तद्वर्णस्य वर्णत्वं यस्य वर्णमयसंहारो भवति सोमविधमेवावरुन्धे देवा वै ब्रह्मन्न वदन्त तत्पर्ण उपासृणोत् सुश्रवा वै नाम पर्णमयसंहारो भवति ब्रह्मवर्चसमेवावरुन्धे प्रजापतिरग्निमसृजता सोमिभेत्रमाधक्षतीति तगं संन्यासमयत् तच्छम्यै समित्वं यच्छमीमयसंहारो भवति शान्त्या अप्रदाहाय अग्ने सृष्टस्य यतः विगङ्गदम्भा आर्च्छत् यद्वैगङ्गदः संहारो भवति
सिद्धा एवावरुन्धे सहृदयोग्निराधेय इत्याहो मरुतोद्भिरग्निमदामयन् तस्य दान्तस्य हृदयमाच्छिन्दन् सा शनिरभवत् यदशनिहतस्य वृक्षस्य संहारो भवति सहृदयमेवाग्निमाधत्ते द्वादशसु विक्रामेष्वग्निमादधीता द्वादशमासा संवत्सरः संवत्सरा देवैनमवरुध्याधत्ते यद्वादशसु विक्रामेष्वादधीता परिमितमवरुन्धीता चक्षुर्निमित आदधीता यद्वादश विक्रामा इति परिमितं चैवापरिमितं च वरुन्धे अनृतं वै वाचा वदति अनृतं मनसा ध्यायति चक्षुर्वै सत्यम् अद्राग्नित्याह अदर्शमिति तत्सत्यं यश्चक्षुर्निमितेऽग्निमाधत्ते सत्य एवै नमाधत्ते तस्मादाहिदाग्निर्नानृतं वदेत् नास्य ब्राह्मणो नाश्वान् गृहे वसेत् सत्येक्यस्याग्निराहितः आग्नेयी वै रात्रिः आग्नेयाः पशवः ऐन्द्रमहः नक्तङ्गार्हवत्यमादधाति पशूनेवावरुन्धे विवाहवनीयम् इन्द्रियमेवावरुन्धे अर्धोदिते सूर्याः वनीयमादधाति एतस्मिन् वै लोके प्रजापतिप्रजा सृजता प्रजा एव तत्यजमानः सृजते अथो भूतं चैव भविष्यच्चावरुन्धे इडा वै मानवीयज्ञानोकासन्यासीत् सा शृणोत् असुराग्निमादधत इति तदगच्छत् आहवनीयमग्र आदधत अथगार्हपत्यम् अथान्वाहार्यवचनं सा ब्रवीत् प्रतीच्ये काकुश्रीरगात् भद्रा भूत्वा परा भविष्यन्तीति यस्यैवमग्निराधीयते प्रतीच्यस्य श्रीरेति भद्रो भूत्वा परा भवति सा शृणोत् एवा अग्निमादधत इति तदगच्छत् एन्वाहार्यवचनमग्र आदधत अथगार्हपत्यम् अथाहवनीयम् साब्रवीत् प्राच्ये शाकश्रीरगात् भद्रा भूत्वा सुवर्गं लोकमेष्यन्ति प्रजान्तु न वेष्यन्त इति यस्यैवमग्निराधीयते प्राच्यस्य श्रीरेति भद्रो भूत्वा सुवर्गं लोकमेति जान्तु न विन्दते साब्रवीदिडामनम् तथा वा अहं तवाग्निमाधास्यामि यथा प्रजया पशुभिर्मिथुनैर्जनिष्यते प्रत्यस्मिन् लोके स्थास्यति अभिसुवर्गं लोकं जेष्यसीति अर्हवत्यमग्र आदधात् अर्हवत्यं वा अनुप्रजा पशव प्रजायन्ते अर्हवत्येनैवास्मै प्रजा पशून् प्राजनयत् अथा अन्वाहार्यपचनं तिर्यङ्गिव वा अयं लोकः अस्मिन्नेव तेन लोके प्रत्यतिष्ठत् अथाहवनीयं तेनैव सुवर्गं लोकमभ्यजयत् यस्यैवमग्निराधीयते
जायते प्रत्यस्मिन् लोके तिष्ठति अभिसुवर्गं लोकं जयति यस्य वा अयथा देवतमग्निराधीयते आदेवता अभ्यो वृष्यते पापीयान् भवति यस्य यथा देवतम् अदेवता अभ्य आवृष्यते वसीयान् भवति भृगोणां त्वां गिरसां मृतपते व्रतेनादधामीति भृग्वं गिरसामादध्यात् आदित्यानां त्वा देवानां मृतपते व्रतेनादधामीत्यन्यासां ब्राह्मणीनां प्रजानां वरुणस्य त्वा राज्ञो व्रतपते व्रतेनादधामीति राज्ञः इन्द्रस्य त्वेन्द्रियेण व्रतपते व्रतेनादधामीति राजन्यस्य मनो अस्त्वाग्रामण्यो व्रतपते व्रतेनादधामीति वैश्यस्य प्रभूनां त्वा देवानां व्रतपते व्रतेनादधामीति रथकारस्य यथा देवतमग्निराधीयते अदेवता अभ्य आवृष्यते वसीयान् भवति प्रजापतिर्वाच सत्यमपश्यते तेनाग्निमाधत्ता तेन वैसार्थोत् भोर्भुवत्सुवरित्याह एतद्वै वाचः सत्यं य एतेनाग्निमाधत्ते बृह्णाच्चेव अथो सत्यप्रासोरेव भवति अथो य एवं विद्वानभिचरति शृणुत एवैनं भूरित्याह प्रजा एव तद्यजमानसृजते भुवैत्याह अस्मिन्नेव लोके प्रतितिष्ठति सुवरित्याह सुवर्ग एव लोके प्रतितिष्ठति त्रिभिरक्षरैर्गार्हवत्यमादधाति त्रय इमे लोकाः एष्वे वैनं लोकेषु प्रतिष्ठितमाधत्ते सर्वैः पञ्चभिराहवनीयं स्वर्गाय वा एष लोकायाधीयते यदाहवनीयः स्वर्ग एवास्मै लोके वाचः सत्यकं सर्वमाप्नोति त्रिभिर्गार्हवत्यमादधाति पञ्चभिराहवनीयं अष्टौ सम्पद्यन्ते अष्टाक्षरा गायत्री गायत्रो अग्निः यावानेवाग्निः समाधत्ते जापति प्रजा असृजता तास्मात् सृष्टा पराचीरायन् ताभ्यो ज्योतिरुदगृह्णात् तञ्ज्योतिपश्यन्ति प्रजा अभिसमावर्तन्त उपरि वाग्निमगृह्णीयादुद्धरण्ये ज्योतिरेव पश्यन्ति प्रजा यजमानमभिसमावर्तन्ते प्रजापते रक्षस्वयते तत्परापतत् तदस्वभवत् तदस्वस्याश्वत्वम् एष वै प्रजापतिः यदग्निः राजापत्योऽश्वः यदश्वं पुरस्तान्नयति स्वमेव चक्षुः पश्यन् प्रजापतिरनूदेति वज्रीवा एषः यदश्वः यदश्वं पुरस्तान्नयति जातानेव भ्रातृव्यान् प्रणुदते पुनरावर्तयति जनिष्यमानानेव प्रतिनुदते ज्ञाहवनीयोगार्हवत्यमगामयत निगार्हवत्य आहवनीयं तौ विभाजन्नाशक्नोत् स्वस्वपूर्ववाट् भूत्वा प्राञ्चं पूर्वमुदवहत् तत्पूर्ववाहपूर्ववाट्त्वं यदस्वं पुरस्तान्नयति विभक्तिरेवैनयोः सा अथो नानावीर्यावेवैनौ कुरुते यदुपर्युपरि शिरोहरेत् प्राणान् विच्छिन्द्यात् अधोधशिरोहरति प्राणानाङ्गोपीछाय यत्यग्रे हरति अथे यत्यथेयति त्रय इमे लोकाः एष्वे वैनं लोकेषु प्रतिष्ठितमाधत्ते प्रजापतिरग्निमसृजता स्वबिभेत् प्रमाधक्षतीति तस्य त्रेधा महिमानं व्यौहत् शान्त्या प्रदाहाय यत्रेधाग्निराधीयते महिमानमेवास्य तद्योहति शान्त्या प्रदाहाय पुनरावर्तयति महिमानमेवास्य सन्दधाति वसुर्वा एषः यदश्वः एष रुद्रः यदग्निः यदश्वस्य पदे अग्निमादध्यात् रुद्राय पशूनपि दध्यात् अपशुर्यजमानस्यात् यन्नाक्रमयेत् अनवरुद्धास्य पशवः स्युः पार्श्वदाक्रमयेत् यथा हि तस्याग्नेरङ्गाराभ्यववर्तेरन् अवरुद्धास्य पशवो भवन्ति न रुद्रायापि दधाति
त्रीणि हवीकं शिनिर्वपति विराज एव विक्रान्तयजमानो नु विक्रमते अग्नये पवमानाय अग्नये पावकाय अग्नये शुचये यदग्नये पवमानाय निर्वपति पुनात्येवैनम् यदग्नये पावकाय उत एवास्मिन्नन्नाद्यन्दधाति यदग्नये शुचये ब्रह्मवर्चसमेवास्मिन्नुपरिष्टाद्दधाति देवासुराः संयत्ता आसन् ते देवा विजयमुपयन्तः अग्नौ वामं वसुसंन्यदधत इदमुनो भविष्यति यदि नो जेष्यन्तीति तदग्निर्नोत्सहमशक्नोत् तत्रेधा विन्यदधात् वसुषु तृतीयम् अप्सु तृतीयम् आदित्ये तृतीयम् तद्देवा विजित्य पुनरवारुरुत्सन्त ते एग्नये पवमानाय पुरोडासमष्टाकपालन्निरवपन् पशवो वा अग्निः पवमानः यदेव पशुश्वासीत् तत्तेनावारुन्धत ते एग्नये पावकाय आपो वा अग्निः पावकः यदेवाप्स्वासीत् तत्तेनावारुन्धत ते एग्नये शुचये असौ वा आदित्यो अग्निशुचिः यदेवादित्यासीत् तत्तेनावारुन्धत ब्रह्मवादिनो वदन्ति तनुवो वा वैताज्ञाधेयस्य आग्नेयो वा अष्टाकपालोऽज्ञाधेयमिति यत्तन्निर्वपेत् नैतानि यथात्मा स्यात् नाङ्गानि तादृगेव तत् यदेतानि निर्वपेत् न तं यथाङ्गानि स्युः नात्मा तादृगेव तत् उभयानि सह निरूप्याणि यज्ञस्य सात्मत्वाय उभयं वा एतस्येन्द्रियं वीद्यमाप्यते यो अग्निमाधत्ते ऐन्द्राग्नमेकादशकपालमनुनिर्वपेत् आदित्यञ्चरम् इन्द्राग्नि वै देवानामयातयामानौ ये एव देवते अयातयाम्नि ताभ्यामेवास्मा इन्द्रियं वीर्यमवरुन्धे आदित्यो भवति इयं वादितिः अस्यामेव प्रतिष्ठति धेन्वै वा एतत्रेदः यदाज्यम् अनडुहस्तण्डुलाः मिथुनमेवावरुन्धे घृते भवति यज्ञस्यालोक्षान्तत्वाय चत्वारार्षेजा प्राश्नन्ति दिशामेव ज्योतिषिजुहोति अशवो वा एतानि हवीगुंषि एष रुद्रः यदग्निः यत्सद्य एतानि हवीगुंषि निर्वपेत् रुद्राय पशूनपि दध्यात् अपशुर्यजमानस्यात् यन्नानु निर्वपेत् अनवरुद्धास्य वसवस्यः द्वादशसुरात्रेष्वनु निर्वपेत् संवत्सरप्रतिमा वै द्वादशरात्रयः संवत्सरे नैवास्मै रुद्रकं समयित्वा पशूनवरुन्धे यदेकमेकमेतानि हवीगुंषि निर्वपेत् यथा त्रीण्यावपनानि पूरयेत् तादृक् तत् न प्रजननमुच्छिगुंषेत् एकन्निरूप्य तरे समस्येत् तृतीयमेवास्मै लोकमुच्छिगुंषति प्रजननाय तं प्रजया वसुभिरनुप्रजायते अथो यज्ञस्यैवैषाभिक्रान्तिः रथचक्रं प्रवर्तयति मनुष्यरथेनैव देवरथं प्रत्यवरोहते ब्रह्मवादिनो वदन्ति होतव्यमग्निहोत्रानाहोतव्यामिति यद्यजुषा जुहुजात् अयथा पूर्वमाहुति जुहुजात् यन्न जुहुजात् अग्निपरा भवेत् तूष्णीमेव होतव्यम् यथा पूर्वमाहुति जुहोति नाग्निपरा भवति अग्निधे ददाति अग्निमुखाने वर्तून् प्रीणाति उपबर्हणं ददाति रूपानामवरुद्ध्यै अश्वं ब्रह्मणे इन्द्रियमेवावरुन्धे धेनुगुंहोत्रे आशिष एवावरुन्धे अनड्वाहमध्वर्यवे पह्निर्वा अनड्वान् पह्निरध्वर्युः पह्निनैव वह्नियज्ञस्यावरुन्धे सुनौ गावो ददाति सुनस्यावरुद्धै
वासो ददाति सर्वदेवत्यं वै वासः सर्वा एव देवता प्रीणाति आद्वादशभ्यो ददाति द्वादशमासा संवत्सरः संवत्सर एव प्रतिष्ठते काममूर्ध्वं देयम् अपरिमितस्यावरुद्धये धर्मशिरस्तदयमग्निः संप्रियः पशुभिर्भवते छर्दिस्तोकायतनयाय यच्छ पादप्राणस्तदयमग्निः संप्रियः पशुभिर्भवते सुदिदन्तोकायतनयाय पितुम्बच प्राचीमनप्रतिसम्प्रेहि विद्वान् अग्नेरग्ने पुरो अग्निर्भवेह विश्वा आसादीद्यानो विभाहि ओर्जन्नो धेहि द्विपदे चतुष्पदे अर्कश्चाक्षस्तदसौ सौर्यस्तदयमग्निः संप्रियः पशुभिर्भवते ते शुक्रशुक्रं वर्चः शुक्रातनोः शुक्रं ज्योतिरजस्रं तेन मेदीदिहितेन त्वादधे अग्निना अग्ने ब्रह्मणा आनसे प्यानसे सर्वमायप्यानसे एते अग्ने शिवे तनवो निराच्च स्वराच्च ते माविशतां ते मा जन्मतां एते अग्ने शिवे तनवो सम्राच्च विभोश्च ते माविशतां ते मा जन्मतां एते अग्ने शिवे तनवो विभोश्च परिभोश्च ते माविशतां ते मा जन्मतां एते अग्ने शिवे तनवो प्रभृत प्रभूतिश्च ते मा विशतां ते मा जन्मतां यास्ते अग्ने शिवास्तनवः ताभिस्वादधे यास्ते अग्ने घोरास्तनवः ताभिरमं गच्छ इमे वा एते लोका अग्नयः ते इदं या वृत्ता आधीयेरन्ने शोचये युर्यजमानं घर्मस्थिर इति गार्हवत्यमा दधाति पादप्राण इत्यन्वाहार्यवचन अर्कश्चक्षुरित्याहवनीयम् तेनैवैनान्यावर्तयति तथा न शोचयन्ति यजमानम् अथन्तरमभिगायते गार्हवत्य आधीयमाने साधन्तरो वा अयं लोकः अस्मिन्नेवैनं लोके प्रतिष्ठितमाधत्ते श्रेयो वसीय आयत्सम्भूतं भूतं चित्रकेतुप्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानादपर्यस्तपन्नभितपन्ने रोचन रोचमान शोभन शोभमान कल्याणाः Thank you.
अस्मिन्नेवैनं लोके प्रतिष्ठितमाधत्ते वामदेव्यमभिगायतौ ध्रियमाणे अन्तरिक्षं वै वामदेव्यम् अन्तरिक्ष एवैनं प्रतिष्ठितमाधत्ते अथो शान्तिर्वै वामदेव्यम् शान्तमेवैनं वसव्यमुद्धरते बृहदभिगायत आहवनीय आधीयमाने वार्हतो वा असौ लोकः अस्मिन्नेवैनं लोके प्रतिष्ठितमाधत्ते प्रजापतिरग्निमसृजता स्वस्वो वारो भूत्वा पराङ्गैत् तं वारवन्ती येनावारयत तद्वारवन्ती यस्य वारवन्ती यत्त्वं शैतेन स्येति अकुरुत तच्छैतस्य शैतत्वं यद्वारवन्तीयमभिगायते वारयित्वैवैनं प्रतिष्ठितमाधत्ते शैतेन स्येति कुरुते घर्मस्य रैदिगार्हपत्यमादधाति सशीर्षाणमेवैनमाधत्ते उपैनमुत्तरो यज्ञो नमति रुद्रो वा एषः यदग्निः स आधीयमान ईश्वरो यजमानस्य पशोनिहिगुंसितोः सम्प्रियः पशुभिर्भुवदित्याः पशुभिरेवैनकं सम्प्रियं करोति पशूनामहिगुंसायै छर्दिस्तोकायतनयाय यच्छेत्याह आसृजमेवैतामासा अस्ते पातप्राणैत्यन्माहार्यपचनं सप्राणमेवैनमाधत्ते सुदिदन्तोकायतनयाय पितुं वचेत्याह अन्नमेवास्मै स्वदयति प्राचैमनुप्रतिशम्रेहि विद्वानित्याह विभक्तिरेवैनयोस्सा अथो नानावीर्यावेवैनौ कुरुते ऊर्जन्नो धेहि द्विपदे चतुष्पद इत्याह आशिषमेवैतामासा अस्ते अर्कश्चक्षुरित्याहवनीयम् अर्को वै देवानामन्नम् अन्नमेवावरुन्धे तेन मेदिदिहीत्याह समिन्ध एवैनम् आनसे व्यानस इति त्रिरुदिङ्गयति त्रय इमे लोकाः एष्वे वैनं लोकेषु प्रतिष्ठितमाधत्ते तत्तथानकार्यम् विङ्गितमप्रतिष्ठितमादधीत उद्धृत्यैवाधायाभिमन्त्रियः अविङ्गितमेवैनं प्रतिष्ठितमाधत्ते विराट्च स्वराट्च यास्ते अग्ने शिवास्तनुवस्ताभिस्वादैत्याः एतावा अग्ने शिवास्तनुवः ताभिरेवैनकं समर्थयति यास्ते अग्ने घोरास्तनुवस्ताभिरमं गच्छेति ब्रूयात् यन्विष्यात् ताभिरेवैनं पराभावयति समीगर्भादग्निं मन्थति यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्त वैशीर्षण्या प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्ना विष्णुप्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्ना लक्ष्मी प्रचोदयात् स्वाहा। Oh,
धननाथो धननाथ सदा वेंकटेशं स्मरामि स्मरामि हरे वेंकटेश प्रसीद प्रसीद प्रियं वेंकटेश प्रयच्छ प्रयच्छ।